एतद् आकाशवाण्याः दिल्ली केन्द्रम् अस्ति। साम्प्रतं संस्कृतसौरभम् इत्येतस्य कार्यक्रमस्य अन्तर्गतं भवन्तः श्रोष्यन्ति वार्ताविशेषम्। वार्तायाः विषयः अस्ति कालिदासस्य काव्येषु पर्यावरणीयं चिन्तनम्। वार्ताकारः अस्ति डॉक्टर नारायणदत्तमिश्रः। सकले अपि संस्कृते साहित्ये नाम वाङ्मये ज्ञानविज्ञानतत्त्वमात्रम् आप्यायितं हि आप्यते। तत्र ज्ञानविज्ञानमये वेदे एव सर्वज्ञानप्रकारकं निरूपितं प्रतिपादितम्, अथवा विशेषतः तु यथा प्रसङ्गं सर्वम् आप्यते एव। वेदादिभ्य एव निःसृतं ज्ञानमयं तथ्यादिकं समग्रं बहुधा काव्यादिषु अपि पदे पदे यथा प्रसङ्गेन एव निरूपितं वयं प्राप्नुमः। अथ यदा भवति आरम्भः काव्यविषयस्य तदा काव्यकर्तृषु अन्यतमः कालिदासः तु सर्वान् एव अतिशेते इति साधारणप्रतिपत्तिः ननु विदुषां समेषां हि समक्षम्। वस्तुतः भासोहासः कविकुलगुरुः कालिदासो विलासः। अथ पुरा कवीनां गणना प्रसङ्गे कनिष्ठिकाधिष्ठितकालिदासः एवं विधाः अनेकाः सूक्तयः कालिदासस्य प्राशंस्यं पुरस्कुर्वन्ति। तावत् वस्तुतः कालिदासेन सर्वविधाः एव भावाः स्वकाव्येषु वर्णिताः। तथापि प्रासङ्गिकं विषयं नाम पर्यावरणीयं चिन्तनं तत्र काव्येषु कथं कालिदासीयेषु काव्येषु कथम् आप्यते तस्य साम्प्रतं चिन्तनं पुरस्क्रियते। वस्तुतः कविना कालिदासेन 7 प्रकारकाणि नाम 7 संख्याकानि काव्यानि लिखितानि सन्ति। तत्र श्रव्यकाव्यम् अथ दृश्यकाव्यम् इति काव्यद्वयं मुख्यतः भवति। तत्र श्रव्यकाव्ये वस्तुतः ऋतुसंहारः भवति, अथ मेघदूतः, अथ कुमारसम्भवम्, रघुवंशं च। वस्तुतः 4 श्रव्यकाव्येषु एव पर्यावरणीयं चिन्तनं कविकालिदासस्य वयं प्राप्तुं शक्नुमः। यथा तत्र विषयः एव अस्ति ऋतुः संहार शब्देन तत्र पर्यावरणस्य उपादानं कथमिव इति वयं स्वयमेव अवगन्तुं शक्नुमः। ऋतुः वस्तुतः पर्यावरणं सन्धारयति, पर्यावरणस्य तत्त्वं संरक्षयति। अत एव काव्यस्य नाम एव ऋतुशब्देन आरभ्यते। अत एव पर्यावरणमत्र समग्रतः ओतप्रोतम् अस्ति इति वयं विचारयितुं शक्नुमः। वस्तुतः वर्षर्तोः प्रभावः ऋतुषु तु सर्वाधिकः इति तु वयं जानीमः एव। अत एव तत्र कविकालिदासेन किं लिखितं वर्षर्तोः विषये तद् वयं साम्प्रतं प्रस्तुमः। वहन्ति वर्षन्ति नदन्ति भान्ति व्यायान्ति नृत्यन्ति समाश्रयन्ति नद्यो घनामत्तगजा वनान्ताः प्रिया विहीनाः शिखिनः प्लवंगाः। अथ शरदर्तोः अपि वर्णनं कवि कालिदासेन तथैव तत्र कृतमस्ति। काशैर्मही शिशिरदीधितनो रजन्यो हंसैर्जलानि सरितां कुमुदः सरांसि सप्तच्छदैः कुसुमभारनतैर्वनान्ताः शुक्ले कृतान्युपवनानि च मालतीभिः। एवमेव अन्येषाम् अपि ऋतूनां बहुवर्णनमाप्यते। यथा वसन्तर्तोः तु बहवः कवयः येऽपि सन्ति ते सर्वे एतस्य विषये श्लोकान् लिखन्ति। तथैव कालिदासेन अपि एकः श्लोकः लिखितः। स श्लोकः ऋतुसंहारे एवमस्ति। द्रुमाः सपुष्पाः सलिलं सपद्मं स्त्रियः सकामाः पवनः सुगन्धे सुखाः प्रदोषाः दिवसाश्च रम्याः सर्वं प्रियं चारुतरं वसन्ते। अर्थात् यदि पर्यावरणं वयं तत्र अक्षुषात् कुर्मः तदानीं वसन्तर्तोः प्रभावेन एव वस्तुतः पर्यावरणस्य स्वारस्यम् अधिकम् अवगन्तुं शक्नुमः। परितः यद् आवरणम् अस्ति वस्तुतः सर्वम् एव वस्तुतः ऋतोः प्रभावेन अधिकाधिकम् अस्मत् सम्मुखम् आयाति। तत्र अग्रिमं काव्यमस्ति मेघदूतनामधेयं। तत्रापि वयं तत्र द्रष्टुं शक्नुमः मेघनाम्ना एतस्य काव्यस्य नामकरणं जातमस्ति। वस्तुतः मेघाः ये भवन्ति तेव वस्तुतः जलम् उत्पादयन्ति पृथिव्याम्। अत एव पृथिव्याः पर्यावरणाय मेघानाम् अतीव वस्तुतः माहात्म्यम् एतावत् तावत् वयम् अत्र अवगन्तुं शक्नुमः। अत एव यदि पर्यावरणीयं चिन्तनं जायते कविकालिदासस्य कृतिषु तर्हि ऋतुसंहारस्य अपि तथैव प्रभावः अस्ति। अथ मेघदूत नाम्ना अपि कथमिव मेघशब्दस्य उपादानं कविना कृतम् अत्रापि पर्यावरणीयं चेतनं पर्यावरणीयां चेतनां वयम् अत्र प्रदर्शयितुं नाम स्पष्टयितुं शक्नुमः। वस्तुतः मेघस्य गमनागमनकालः नाम तत्र भ्रमणकालः यः आसीत् यः अस्ति वा निरूपितः तत्र तेनैव माध्यमेन वयं नदीनां पर्वतानाम् अन्येषां स्थलानां यद्वर्णनं कविकालिदास विहितं वर्णनम् अस्ति तद्द्वारैव वस्तुतः वयं जानीमः यत् कथमिव मेघस्य आधारेण एव वस्तुतः अन्येषां समेषामपि पर्यावरण घटकानां प्राकृतिकानाम् अथवा तत्र मानव निर्मितानाम् अन्येषामपि यानि वस्तुतः घटकानि पर्यावरणं प्रभावयन्ति
भावयन्ति तेषामपि वर्णनं मेघदूते प्राप्यते। अतः नाम एतदतिरिक्तं कुमारसम्भवनामधेयं तत्र काव्यमस्ति। हिमालयस्य वर्णनं तत्र तेनैव माध्यमेन वयं तत्र प्राप्तुं शक्नुमः, यद्द्वारा वयं कथयितुं शक्नुमः यत् वस्तुतः नगाधिराजः यः शब्दविशेषः अस्ति तेनैव वयं ज्ञातुं शक्नुमः यत् कथमिव नगाधिराजः केवलं तस्य उच्चस्थितिकारणादेव नास्ति, अपि तु पर्यावरणमस्ति। वस्तुतः तेनैव हिमालयपर्वतेन तत्र उत्तरतः शीतवायुः यः आयाति तं वायुम् अवरुणद्धि वस्तुतः हिमालयपर्वतः। अत एव अत्र तत्र शीतर्तोः अधिकप्रभावः न जायते, अत्र मरुस्थलत्वम् अत्र न जायते। अत एव एवं तत्र वयं कथयितुं शक्नुमः यत् साङ्केतिकदृष्ट्या पर्यावरणतत्त्वम् एवं कविना कालिदासेन हिमालयमाध्यमेन विहितमस्ति। अतः एतदतिरिच्य वस्तुतः रघुवंशनामधेये काव्ये अपि पर्यावरणीयं चिन्तनमस्ति। वयं वनस्पतीनां विषये बहु किमपि तत्र अन्वेषणं कुर्मः कवि कालिदासस्य कृतिषु। यदा पशूनां जीवजन्तूनां वस्तुतः यत् वयं वर्णनं प्राप्नुमः तद्वारा अपि पर्यावरणतत्त्वस्य एव वस्तुतः माहात्म्यं वयं तत्र विशदयितुं शक्नुमः। तत्र राज्ञः दिलीपस्य या गोसेवा वर्णिता अस्ति तत्र केवलः भक्तिभावः एव नास्ति, वस्तुतः तत्र भक्तिभावम् अतिरिच्य पशूनाम् अपि पर्यावरणपदार्थे किं माहात्म्यमस्ति, किं वैशिष्ट्यमस्ति, तेषाम् उपस्थित्या पर्यावरणे वस्तुतः कियान् प्रभावः जायते तत्सर्वं तत्र वयं प्राप्तुं शक्नुमः। अत एव पुष्पकविमानयात्रा प्रसंगे अपि तत्र बहूनां स्थलानां सागरवर्णनक्रमे अपि रघुवंशीये तत्र वयं सागरस्य माहात्म्यमपि अङ्गीकर्तुं शक्नुमः। एवं श्रव्यकाव्येषु पर्यावरणपरं चिन्तनं वयम् एवं तत्र आप्नुमः। अथ क्रमः अस्ति कालिदासस्य काव्येषु दृश्यकाव्येषु किमस्ति पर्यावरणं चिन्तनम् इति। वस्तुतः कविना कालिदासेन काव्यत्रयं लिखितमस्ति दृश्यकाव्यान्तर्गतम्। प्रथमं मालविकाग्निमित्रं, द्वितीयं विक्रमोर्वशीयम्, अथ तृतीयं तु बहु प्रसिद्धं सर्वे जानन्ति अभिज्ञानशाकुन्तलम् इति। इदानीं मालविकाग्निमित्रे पर्यावरणीयं यथार्थस्वरूपं किं वर्णितमस्ति साङ्केतिकरूपेण। वस्तुतः तत्र उद्यानादीनां बहु प्रसङ्गः वर्णितः अस्ति। उद्यानानां माहात्म्येन, वृक्षाणां माहात्म्येन, वस्तुतः स्वच्छपर्यावरणस्य माहात्म्येन एवं वयम् अङ्गीकर्तुं शक्नुमः यत् पर्यावरणपदार्थः एव कविकालिदासाय वस्तुतः अप्रेतः आसीत्। विक्रमोर्वशीयम् एवं तत्रापि एवमेव प्रसङ्गाः वर्णिताः सन्ति यत्र उद्यानादीनां वर्णनं बहु किमपि आप्यते। इतः अतिरिक्तम् अभिज्ञानशाकुन्तलं तत् वस्तुतः नाटकविशेषः अस्ति एषः। तत्र किं किं तथा वर्णितमस्ति, वस्तुतः पञ्चमहाभूतैः सम्बद्धमेव वस्तुतः मङ्गलाचरणम् अभिज्ञानशाकुन्तलस्य अस्ति। तत्र अष्टधा मूर्तीनां तत्र वर्णनम् आप्यते, परन्तु तत्र पञ्चमहाभूतानां यद् स्वारस्यमस्ति, यद् माहात्म्यमस्ति तद्द्वारैव मङ्गलात्मिकी या दृष्टिः अस्ति सा कविना कालिदासेन तत्र सम्मुखीकृता अस्ति। तद्वदेव निवाराः गर्भकोटर्मुखभ्रष्टास्तरूणामधः एवं तपस्वी जनानां वस्तुतः कथमिव जीवनं जायते स्म, संसारसंयोगं संत्यज्य केवलं सन्तोषेण वस्तुतः जीवनं यापयन्ति स्म, भोजनं कुर्वन्ति स्म, तद् एतद् श्लोकमाध्यमेन ज्ञातुं शक्नुमः। एवमेव अन्ये अपि प्रसङ्गाः यथा शकुन्तलागत पर्यावरणपरं चिन्तनं तत् तया यः स्नेहविशेषः प्रदर्शितः आसीत् पर्यावरणपरः स्नेहः, वस्तुतः तत्सर्वमेव वयम् अभिज्ञानशाकुन्तले अपि द्रष्टुं शक्नुमः। समग्रतः यदि वयं कथयितुं शक्नुमः तर्हि वस्तुतः सारविशेषः एष एव यत् कविना कालिदासेन स्वसप्तसु एव काव्येषु बहु किमपि पर्यावरणपरं चिन्तनं वर्णितम् अस्ति। तत् सौन्दर्यनामधेयेन स्यात्, तत् प्रकृत्या स्यात्, तद् चरित्रमाध्यमेन वा स्यात्, वस्तुतः सर्वमपि पर्यावरणपरं चिन्तनमेव अस्माभिः दरीद्रष्टुं शक्यते, तत्र वर्णयितुं शक्यते। साम्प्रतं भवन्तः शृण्वन्तः आसन् संस्कृतसौरभं कार्यक्रमान्तर्गतं वार्ताविशेषं। यदीयविषयः आसीत् कालिदासीयकाव्येषु पर्यावरणपरं चिन्तनम्। वार्ताकारः च आसीत् डॉक्टर नारायणदत्तमिश्रः। एतेन सहैव वार्ताकार्यक्रमः याति सम्पन्नताम्। नमो नमः।